सहस्रशीर्षा पुरुषः सहस्राख्यः सहस्रपात् सभूमि गुं सर्वतः स्पृत्वा अत तिष्ठ दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यं उतामृततु शेषानु यदन्नेनातिरोहति एतावानस्य महिमा तु जयागुश्च पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वम् उदेति पुरुषः पादशेहा भवेत् पुनः ततो विश्वज्ञव्यक्रामश्च शनान् शनयोभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद् भूमिमथो पुरः तस्माज्जज्ञास्सर्वहूतः संभृतं प्रोषराज्यं वसुगुंस्तागुश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माज्जज्ञास्सर्वहूतः रुचः सामानि जज्ञिरे छन्दार्गुषि जज्ञिरे तस्माज्जुः तस्मादजायत तस्मादस्वाजायन्त ये केचोभयादतः गावो जज्ञिरे तस्माजाता अजावयः तं यज्ञं वरिषि प्रक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च जे यत्पुरुषं व्यतधू कतिदा व्यकल्पयन् मुखं किमस्य सित्किमि बाहु किमुरुपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजनः कृतः रुतदस्य यद्वैश्यः पदव्याङ्गुशूद्रो अजायत चन्द्रमा मनसो जात चक्षुसूर्योजायत श्रुत्राद्वायुश्च प्राणाश्च मुखादग्निरजायत नाभ्यं आसीदन्तरिक्षागुं शिरस्मदौ समवर्तिति पदभ्यं भूमिर्विशः श्रोत्रा तथा लोकम् अकल्पयत् यत्पुरुषेण हविषा देवा यज्ञं मतन्वत वसन्तो अस्यासिदाज्यं ग्रीष्मैभ्मः शरद्धवी सप्ताशासनपरिधयस्त्री सप्तसमिदः कृतः देवा यज्ञं तन्वानावघ्नन् पुरुषं पशु यज्ञेन यज्ञमयजन्तदेवा तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सचन्त यत्र पूर्वे सद्यः सन्ति देवः अद्य अद्य संवृतः पृथिवीरसा च विश्वकर्मणः समवर्ततग्रे तस्य तुष्टाभिदधद्रूपमेति तन्वर्तस्य देवत्वमाजनमग्रो वेदाहमेतं पुरुषं महन्तं मादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते अयनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य जोनिं परिपश्यन्ति धीरा तस्मिन् हततुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानं पुरोहितः पूर्वो जो देवभ्य रजातो नमो रुचाय ब्रह्मये रुचं ब्रह्मं जनयन्तु देवा अग्रे तद्ब्रुवञ्जस्तेवं ब्राह्मणो विद्यातस्य देवा असन्नुषे श्रीश्चते लक्ष्मीश्च पत्न्या अहोरात्रे पार्श्वनक्षत्राणि रूपमस्यनो व्यातम् इषन्निषाणां महिषाणः सर्वलोकं महिषाणः ॐ नमो भगवते वासुदेवाय श्रीकृष्णार्पणमस्तु।